घटे व्याख्याने भाषादृष्ट्या याः युक्तयः परिष्कारं सूचयन्ति तासां विषये विचारः अनुवर्तितः। तत्र विवरणदृष्ट्या याः युक्तयः सहकुर्वन्ति विशेषेण तत्र व्याख्यानम् इति वा निदर्शनम् इति वा उपमानम् इति वा एताः युक्तयः सहकुर्वन्ति इति दृष्टम्। भाषा विवरणात्मिका यथा भवेत्, भाषा तत्र स्वारस्यकरान् विषयान् सूचयेदपि। सर्वमपि तत्र स्फुटं स्पष्टं वक्तव्यमिति नास्ति। केचन अर्थाः सङ्केतिताः अपि भवितुमर्हन्ति। भाषायाः तादृशं सामर्थ्यम् अस्ति इति अलङ्कारिकाः जानन्त्येव, ध्वनिः इत्येतत्। तर्हि भाषायां शोधभाषायां विशेषतः स च ध्वनिः आनेतुं शक्यते। तदर्थमपि चिन्तनं कृतमस्ति तन्त्रयुक्तिकारैः। तदर्थमपि द्वे युक्ती स्तः, तयोः विषये पश्यामः। अन्ते च नूतनविचार आविष्करणाय अपि एका युक्तिः कथिता अस्ति, स्वसंज्ञा इति। तस्याः विषये अस्मिन् व्याख्याने किञ्चित् विशेषतः अवलोकयामः। प्रथमम् अर्थसङ्केतदृष्ट्या वाक्यशेषः इति युक्तिः अस्ति। वाक्यशेषयुक्तेः कः अर्थः? आचार्यः कौटिल्यः वदति, येन वाक्यं समाप्यते सः वाक्यशेषः इति। कदाचित् वाक्यानि परिपूर्णानि कदाचित् न भवन्ति। तत्र अवशिष्टः भागः, अवशिष्टस्य भागस्य उक्ते अनुक्ते सत्यपि स्वयं सः अर्थः मनसि स्फुरति, परन्तु तद् योज्यते चेत् इतोपि स्पष्टप्रतिपत्तिर्भवति। वाक्यशेषयुक्तिं वयं विशिष्य व्याख्यानेषु पश्यामः। इति वाक्यशेषः इति स्पष्टप्रतिपत्त्यर्थं कदाचित् वाक्यशेषं तत्र व्याख्यातारः योजयन्ति मूलग्रन्थे। तर्हि वाक्यशेषः प्रयोक्तुं शक्यः। नाम यथा कानिचन पदानि त्यक्तानि सन्त्यपि मनसि स्फुरन्ति, तथा वाक्यप्रयोगः कर्तुं शक्यते। तदेव किञ्चित् तस्य विवरणं। यल्लाघवार्थम् आचार्येण वाक्येषु पदम् अकृतं लाघवं भवतु वाक्यस्य इति कृत्वा आचार्यः कानिचन पदानि त्यजति। गम्यमानतया पूर्यते, मनसि तद् गम्यते तत्। अतः आवश्यकं चेत् व्याख्यातारः तत् पूरयन्ति। अतः तत्र मूललेखकेन वाक्यशेषस्य प्रयोगः कर्तुं शक्यते, नाम पदानि त्यक्तुं शक्यन्ते इति। अस्य उदाहरणम् इदं पश्यामः। छिन्नपक्षस्येव राज्ञः चेष्टानाशश्च, तत्र शकुनेरिति वाक्यशेषः इति। तत्र इदं कौटिल्यस्य उदाहरणं, तत्र अर्थशास्त्रस्य उदाहरणं। तत्र वाक्यशेषस्य प्रयोगं, तस्य विवरणम् अपि आचार्यः कौटिल्यः एव प्रदर्शयति। तत्र विशिष्य तत्र वयं पूर्वं दृष्टवन्तः पूर्वक्ष युक्तेः उदाहरणत्वेन तत्र अमात्यव्यसनं गरीयः इति भरद्वाजस्य वचनं यदस्ति, तत्र भरद्वाजः दृष्टान्तमपि ददाति। किमर्थम् अमात्यव्यसनं गरीयः इति। तत्र तदिदम् उदाहरणं, तत्र निदर्शनम् इदं भवति। तत्र छिन्नपक्षस्येव राज्ञः चेष्टानाशश्च इति। तन्नाम यदि अमात्यः मन्त्री व्यसने पतितः भवति, तर्हि तस्य किं भवति? राज्ञः चेष्टानाशः भवति। नाम मुख्यानि कार्याणि यानि करणीयानि सन्ति मन्त्रिद्वारा अमात्यद्वारा, तानि सर्वाण्यपि कार्याणि तत्र स्थगितानि भवन्ति इति कृत्वा राज्ञः चेष्टानाशः भवति। कथं? छिन्नपक्षस्य इव। राजा छिन्नपक्षः इव भवति इति। मम अत्र स्वयं ज्ञायते छिन्नपक्षः तत्र पक्षी
छिन्नपक्षः पक्षी यथा तत्र नष्टचेष्टः भवति, एवं राज्ञः अमात्यः तत्र पक्षस्थानीयः, तत्र अमात्ये व्यसनापन्ने तर्हि राज्ञः चेष्टानाशः भवति इति। अत्र छिन्नपक्षस्येव क्षिणः अथवा छिन्नपक्षस्येव शकुनेः, शकुनी नाम पक्षिः एव, पक्षी एव, शकुनिः नाम पक्षी एव। तस्मात् तत्र शकुनी शब्दस्य अस्मिन् वाक्ये प्रयोगः सौन्दर्यं न आवहति। छिन्नपक्षस्यैव तत्र छिन्नौ पक्षौ यस्य सः छिन्नपक्षी तस्य छिन्नपक्षस्य इति तत्र बहुव्रीह्या तत्र छिन्नपक्षपदं बहुव्रीहि पदं, तत्र अन्यार्थप्रधानता, तत्र अन्यो अर्थः पक्षी इत्येतत् सर्वमपि गम्यते। अतः तत् गम्यमानतया अत्र आचार्यः अत्र अस्मिन् वाक्ये शकुनेः इति पदस्य प्रयोगं, पक्षिणः इति पदस्य प्रयोगं न कृतवान्। तथापि सर्वे अवगच्छन्ति। अस्तु, अत्र अवगमः यदि न स्यात् तर्हि वाक्यशेषः कः? शिष्टं पदं यद् न उच्चरितं तत् किं? शकुनेः इति। अतः तत्र अस्माकं वाक्ये उभयथापि वाक्यशेषस्य उभयथा प्रयोगः भवितुमर्हति। नाम मम तं वाक्यानि लाघवार्थं वाक्यशेषवन्ति वाक्यानि कर्तुं शक्नोमि। नाम तत्र गम्यमानतया कानिचन पदानि अहं त्यक्तुं शक्नोमि, येन कश्चन पाठकः चिन्तयेत्, ओ किम् उच्यमानमस्ति इति। भाषा सौष्ठवं, भाषा सौन्दर्यं वर्धते। परन्तु यदि स एव वाक्यशेषः अत्र अर्थबोधे तत्र समस्यां जनयेत्, तर्हि अत्र वाक्यशेषः कः? तत्र उद्दिष्टं गम्यमानं पदं, गम्यमानतया परित्यक्तं किं पदं, तदहं योजयितुं शक्नोमि। एवम् उभयथापि वाक्यशेषः व्याख्याने तत्र शिष्टं पदं लेखनीयमेव, मूलकारेण तत्र पदं त्यक्तुं शक्यते वाक्यशेषयुक्तेः प्रयोगेन। अतः मूले अपि वाक्यशेषस्य प्रयोगः भवितुमर्हति पदत्यागेन, व्याख्याने अपि वाक्यशेषस्य प्रयोगः भवितुमर्हति पदस्य गम्यमानस्य सूचनेन इति। एवं भाषायां ये तत्र अत्यन्तं समीचीनाः अंशाः ते योजयितुं शक्याः इति। अतः इदं तत्र उदाहरणं भवति। तस्मात् तत्र भाषागुणवत्तायाः वर्धनं तत्र शोधकर्ता वाक्यशेषस्य उभयथा प्रयोगेण, तत्तत् सन्दर्भे उभयथा प्रयोगेण विवेकपूर्वं वर्धयितुं शक्नोति। तत्र वाक्यशेषस्य प्रयोगेण गवेषकस्य भाषागुणवत्तायां प्रतिबद्धता ज्ञातुं शक्या। तत्र परीक्षकेण ग्रन्थस्य अनेन प्रबन्धस्य सौष्ठवं वर्धितं वा इत्यपि परीक्षेत परीक्षकः, इवाल्युवेटर्। इदानीं पुनः अर्थसङ्केतार्थम् अपरापि काचित् युक्तिः अस्ति, स्थापत्तिः इति। अत्र वैशिष्ट्यं नाम पूर्वत्र अस्माभिः दृष्टम् उपमानं नाम किञ्चन प्रमाणं, तत् प्रमाणम् अत्र भाषादृष्ट्या काचित् युक्तिः, एवमेव अर्थापत्तिः अपि किञ्चन प्रमाणं, परन्तु भाषादृष्ट्या अपि नाम यथार्थज्ञानप्रदायकं प्रमाणमिति तत्र मीमांसकाः वेदान्तिनः च भावयन्ति। अत्र अर्थापत्तेः किञ्चित् तत्र संकुचितं कार्यमस्ति, अथवा तत्र फोकस्ड् वर्क्, केन्द्रीकृतं कार्यमस्ति। भाषासौष्ठववर्धनं भाषाप्रयोगे तादृशं कर्तुमर्हति। यतोहि किमर्थम् अत्र भाषा दृष्ट्या अस्य सङ्कोचः क्रियते इति चेत् आचार्येण कौटिल्येन तथैव उदाहरणं प्रदर्शितम्। ओ, इयं भाषासम्बद्धा युक्तिः इति तस्य उदाहरणेनैव स्पष्टं ज्ञायते। तर्हि अर्थापत्तिः इत्यस्य निर्वचनं किं? यदुक्तम् अर्थात् आपद्यते सा अर्थापत्तिः इति। अकीर्तितम् अर्थात् आपद्यते इति। नाम एतस्य वाक्यशेषस्य च कः भेदः? वाक्यशेषे एकस्मिन् वाक्ये एव कश्चन अंशः परित्यज्यते, कानिचन पदानि परित्यज्यन्ते, परन्तु अत्र वाक्यानि पूर्णानि भवन्ति, परन्तु तस्य विवरणं किञ्चित् मनसि स्फुरति।
आवश्यकं चेत् तद् विवरणमपि द्वित्रवाक्यैः लेखितुं शक्यते, परन्तु अत्र वाक्ये कश्चन अंशः अपूर्णः न भवति। वाक्यं तु सेमाण्टिकलि इट् विल् बि कम्प्लीट्, परन्तु तद्गत अर्थः मनसि स्फुरति इति। तत्र सः अर्थापत्तेः वाक्यशेषस्य च भेदः इति अवगन्तव्यम्। उदाहरणं वयं पश्यामः। चरकसंहितातः एव उदाहरणम् एकमस्ति। न नक्तं दधि भुञ्जीत न चाप्यघृतशर्करम् इति उदाहरणम्। तत्र नक्तं दधि न भुञ्जीत, दधि च यदा भुङ्क्ते अघृतशर्करम् अपि न भुञ्जीत इति उच्यते। तर्हि विशिष्य तत्र न नक्तं दधि भुञ्जीत इत्युक्ते यथा नक्तं दधिभोजननिषेधः अर्थात् दिवा भुञ्जीत इत्यापद्यते। अत्र वाक्यं पूर्णं, न नक्तं दधि भुञ्जीत इति वाक्यं पूर्णं, परन्तु अनेन द्योतितः अर्थः कः? निषेधः नक्तं दधिभोजनस्य। तर्हि दधि इति कश्चन खाद्यपदार्थः, तर्हि तस्य भोजनं, तस्य अव्यवहारः एव न करणीयः वा इति चेत्, यतः सः भोज्यपदार्थः, यतः तस्य नक्तं निषेधः, तर्हि दिवा तस्य भोजनं कर्तुं शक्यते इति अर्थः तापद्यते इति। एवं तस्य अर्थापत्ति मनसि स्वयं चिन्तयितुं तर्हि अस्मिन् समये इदं न भोक्तव्यम् इति आयुर्वेदः वदति चेत्, तर्हि अन्यस्मिन् समये भोक्तुं शक्यते इति सः अध्येता वैद्यः अपि अवगच्छेत्। नाम यदा जनान् प्रति सः वैद्यकीयं ज्ञानं ददाति तदा अर्थापत्तिम् उपयुज्य सः ग्रन्थं तत्र बोधयेत् जनान् प्रति। एवमेव शोधलेखकः अपि कदाचित् तादृश अर्थादापद्यमानान् अर्थान् किञ्चित् सः स्वग्रन्थे योजयितुं शक्नोति। पुनः वैद्यकीयसंहितातः एव पुनः अन्यद् उदाहरणं प्रदर्श्यते सुश्रुतसंहितातः। अधुना ओदनं भोक्ष्ये इत्युक्ते अर्थादापन्नं भवति नायं पिपासुः यवागुमिति। इदं किञ्चन विशिष्टम् उदाहरणं भवति। कश्चन रोगी अस्ति, सः रोगी किं वदति? अहम् ओदनं भोक्ष्ये, अहम् अन्नमेव खादितुम् इच्छामि इति वैद्यस्य समीपे रोगी वदति। तस्य अर्थापत्तिः वैद्येन गृहीतव्या। किम्? अर्थात् नायं पिपासुः यवागुमिति, परं कृपया यवागुं न प्रयच्छन्तु, मम आरोग्यं किञ्चित् दृढं जायमानमस्ति। नाम शरीरे तथा कदाचित् प्रवृत्तिर्भवति। अयं ज्वरग्रस्ताश्चेत् झटिति यवागुमेव प्रयच्छन्ति। अस्तु, कश्चन कालः अतीतः, तदनन्तरं सः रोगी वदति अलं यवाग्वा इति। यदा सः वदति तर्हि तस्मै ओदनं दातुं शक्यते। अथवा सः यः निरन्तरं यवागुं भुञ्जानः अस्ति सः कदाचित् वदेत् अहम् ओदनं भुञ्जे इति चेत् इतः परं मां यवाग्वा मा पीडय इति। तर्हि एवं रोगिणां मानसिकभावं, तत्र अर्थादापद्यमानान् अर्थान् सः अवगन्तुं शक्नोति। तेन कदाचित् आरोग्ये आन्तरिकी वृद्धिर्जाता स्यात्। तस्मादेव एतावत्पर्यन्तं यवागुमेव पिबन् रोगी इदानीं वदति ओदनं भोक्ष्ये इति। अतः सूक्ष्मेक्षिकया वैद्यः तत्र रोगिणां वाक्यानि तत्र परिशीलयेत्। एतद् वैद्यस्य एव इति न, तत्र भिषग् रोगी उपस्थाता नाम अटेण्डेण्ट् भवति खलु, रोगिणः अटेण्डेण्ट्, ते अपि एतत् जानीयुः। तर्हि वैद्याः वा उपस्थातारः वा वाक्याद् अर्थापत्तिम् अवश्यमेव गृह्णीयुः इति। तस्मात् अर्थापत्तिः यथा भाषायां किञ्चन सौष्ठवम् आदधाति, एवमेव वैद्यकीय चिकित्सा सन्दर्भेऽपि अर्थापत्तेः विशिष्टं स्थानमस्ति। यद् जागरूकतया वैद्यादिभिः तत्र उपचारं ये प्रयच्छन्ति, नाम वैद्यकीयम् उपचारं ये प्रयच्छन्ति, तैः अर्थापत्तिः सम्यगेव तत्र ज्ञातव्या इति। अर्थापत्तिः इति युक्तेः उदाहरणद्वयम् उभयमपि वैद्यकीयस्यैव। तत्र तस्मात् एतत् चिन्तनप्रेरणं वैद्यः चिन्तयेत् उपविश्य, रोगी एवं वदति खलु, तस्य कः अर्थः, किं तत्र अर्थादापन्नम् इत्येवं तत्र चिन्तनप्रेरणं कर्तुं शक्नोति ग्रन्थकृत्। स्वस्य वाक्यैः अपि तथा
चिन्तनप्रेरणार्थम् अर्थापत्तिम् उपयोक्तुं शक्नोति। किञ्च परीक्षकः अपि अर्थापत्तेः प्रयोगः अस्ति वा येन अन्तर्निहितार्थवत्वं कदाचित् ग्रन्थस्य भाषायाम् अन्तर्निहितार्थवत्वं यथा स्यात् तथा वाक्यानि कदाचित् प्रयुक्तानि वा, एतत् सर्वं कदाचित् कथं भवति इति चेत् तत्र अपेक्षिताः नाम फण्डमेण्टल् युक्तयः इति काश्चन भवन्ति। नाम अवश्यं ग्रन्थे भवेयुरेव इति, यथा आरम्भे अस्माभिः दृष्टं तत्र अधिकरणयुक्तिः विधानयुक्तिः एतत् सर्वं मैण्डेटरी अनिवार्यतया एताः युक्तयः भवेयुरेव, नाम सम्यगेव भवेयुः। नाम अर्थापत्यादिकाः युक्तयः तादृश्यः भवन्ति चेत् उत्तमम्, भवन्ति चेत् भाषा इतोपि परिष्कृता, भवन्ति चेत् भाषायां तत्र चिन्तनप्रेरणं, भाषायाम् अन्तर्निहितार्थवत्वं, भाषायां गाम्भीर्यं, भाषायां विद्वत्ता, सो दीस् आर् आल् प्रिफर्ड बट नॉट मैंडेटरी इति युक्तिषु अपि वैविध्यं वयं द्रष्टुं शक्नुमः। इदानीं तत्र तन्त्रयुक्तिषु 32 तन्त्रयुक्तिषु 32 कौटिल्य तन्त्रयुक्तिषु इयम् अन्तिमा युक्तिः भवति। नाम वाक्यशेषः अर्थापत्तिः इति एतत् युक्तिद्वयं किं सूचयति स्म इति चेत् अर्थसङ्केतः कथं कर्तुं शक्यते। कदाचित् वाक्यात् कानिचन पदानि त्यक्तुं शक्यन्ते, कदाचित् वाक्यानि पूर्णानि परन्तु तेन अन्य एव अर्थः बोध्यते इत्यादि। एवम् अर्थसङ्केतार्थं युक्तिद्वयम्। अधुना तत्र नूतनपदसृष्ट्यर्थं तन्त्रयुक्तिः तत्र प्रचोदनां प्रयच्छति। तादृशी तन्त्रयुक्तिः स्वसंज्ञा इति। परैः असंमितः शब्दः स्वसंज्ञा इत्युच्यते। नाम परेषां नाम इतरेषां ग्रन्थानाम् अथवा इतरशास्त्रेषु तत् पदं तस्मिन् अर्थे न प्रयुक्तम् अथवा तत् पदमेव न प्रयुक्तम् इति चेत् तत् स्वसंज्ञा इति। किमर्थम् इदं क्रियते इति चेत् कदाचित् विशिष्ट शोधकार्यं कुर्वद्भिः विशिष्ट संदर्भाः विशिष्ट परिस्थितयः अवलोक्यन्ते, शोधकार्य निष्कर्षत्वेनापि ते अंशाः तत्र निष्पद्यन्ते, तत्र आगच्छन्ति। तर्हि ते अंशाः ये आविष्कृताः नाम भौतिके प्रपञ्चे आविष्कृताः, तर्हि तेषां कृते पदं प्रयोक्तव्यम्। एषु दिनेषु तत्र AI इति आगतमस्ति, आर्टिफिशियल् इंटेलिजेंस इति आगतमस्ति। इतः पूर्वं सः पदार्थः न आसीत्, तदर्थं पदम् आविष्कर्तव्यं, स्रष्टव्यम् इत्यादि। कृत्रिम बुद्धिः इत्यादि। तस्मात् एवमेव तत्र स्वस्य कार्यवशादेव स्वस्य शोधकार्यवशादेव नूतनः कश्चन सिद्धान्तः नूतनः कश्चन तत्र अंशः तत्र निष्पन्नः, तर्हि तेषां कृते अपि पदानां प्रयोगः स्रष्टुं शक्यः। अथवा स्वग्रन्थस्य व्यवहारनिर्वहणार्थं काश्चन स्वयं संज्ञाः स्रष्टुं शक्यन्ते, ताः अपि स्वसंज्ञाः इत्युच्यन्ते। उदाहरणार्थं पाणिनीये शास्त्रे तत्र गुणः वृद्धिः अदेङ्गुणः इत्युच्यते, इत्यादि संप्रसारणम् इत्युच्यते। नानाविधाः स्वसंज्ञाः। यतोहि किमर्थं ताः संज्ञाः कृताः, यतोहि तत्र अग्रिमेषु सूत्रेषु अत्र गुणः क्रियताम् इति उच्यते चेत् अलं तानि अक्षराणि सर्वाण्यपि तत्र प्रस्फुरन्ति। स्वग्रन्थस्य व्यवहारनिर्वहणार्थं कश्चन ग्रन्थकृत् ग्रन्थान्तः विद्यमानतत्त्वानां सङ्केतनार्थं संज्ञाः द्रष्टुं शक्नोति। अथवा तादृशं पदार्थं यदि कश्चन शोधकर्ता आविष्कृतवान् यदर्थं तत्र नूतनानां पदानां सृष्टिः अपेक्षिता, स्वसंज्ञा इत्युच्यते इति। पूर्वमेव एतत् प्रसिद्धमेव, परन्तु काचित् युक्तिः नाम शोधकर्ता मनसि निधातव्या युक्तिः तेन प्रयोक्तुमपि शक्यते इति ज्ञापनं तावत् तन्त्रयुक्ति अन्तर्गततया पठनेनैव सिद्ध्यति इति सः गुणः अस्माभिः स्मर्तव्यः। उदाहरणं कौटिल्य अर्थशास्त्रे एव स्वसंज्ञायाः उदाहरणं द्रष्टुं शक्यते। भूम्यन्तर भूम्येकान्तर इत्यादि पदानि तत्र स्वयं सृष्टानि। तत्र कौटिल्येन तत्र भूम्यन्तरा नाम सः अर्थः
स्वभूम्यव्यवहिता भूमिः नैबारित्युच्यते, प्रतिवेशी इत्युच्यते। तदर्थं कौटिल्यः भूम्यन्तरा इति पदं सृष्टवान्। एवमेव भूम्येकान्तरा, देशेन एकेन व्यवहिता भूमिः, सा भूम्येकान्तरा भवति। मम भूमिः अन्यस्य कस्यश्च न भूमिः, तृतीया काचित् भूमिः यस्य विषये अहम् उल्लेखं कर्तुम् इच्छामि, सा भूम्येकान्तरा इति भवति। अतः इदं तत्र भूम्येकान्तरा भूम्यन्तरा इत्यादिकं तत्र अर्थशास्त्रीय स्वसंज्ञाः भवितुमर्हन्ति। तत्र पाणिनीय स्वसंज्ञास्तु गुणः, वृद्धिः, सम्प्रसारणम् इत्यादि तत्र उदाहरणानि तु पूर्वमेव उक्तानि। एवं चरकसंहितायामपि पदानि सन्ति, किन्तु एतत्तु विशिष्टं भवति। जेन्ताक, होलक इत्यादि पदानि सन्ति। तन्नाम अत्र तु वस्तुतः काचित् प्रक्रिया सृष्टा, तदर्थं पदानि आविष्कृतानि। सोऽयं विशेषः, वैज्ञानिकम् आविष्करणं किञ्चन कृतं, तदर्थं नूतनं पदं सृष्टं। नाम पूर्वं स्वेदनप्रक्रिया इत्युक्तं, ज्वरचिकित्सार्थं स्वेदनप्रक्रिया इत्युक्तं। तत्र स्वेदनं कथं कथं कारयितुं शक्यते, त्रयोदशविधस्वेदः, त्रयोदशविधः भवितुमर्हति इति पूर्वमुक्तं। तत्र स्वेदोत्पादनं कथम् इति चेत् जेन्ताक इति, हीटेड् अंडर्ग्रौण्ड् सेल्लार् इत्यस्य जेन्ताक इति नाम। नाम भूमेः अधः तत्र कश्चन प्रकोष्ठः इव निर्माय तत्र औष्ण्यं प्रदाय तत्र रोगिणः प्रवेशः, तत्र सः भवेत्, तेन तत्र सः स्वेदनम् अनुभवेत्। भूम्यधस्तात् स्थित्वा स्वेदनं यदि अनुभवति, तत्र अंडर्ग्रौण्ड् सेल्लार्, सः प्रकोष्ठः जेन्ताक इति शब्देन, जेन्ताके प्रविश्य सः स्वेदनम् अनुभवति। होलक इत्यस्ति, होलक इति चेत् तत्र कश्चन तत्र कटः भवति, कटः नाम कटः न, तत्र शय्या भवति, काट् भवति, तस्य अधः गोः इदं गोमयं यदस्ति, डङ्ग् तत्र शुष्कं तदस्ति, तद् अधः संस्थाप्यते, तस्य ज्वलनं क्रियते, ततः धूमः आयाति, ततः औष्ण्यम् आयाति। औडङ्ग् द्वारा स्वेट् अनुभूयते खलु, औडङ्ग् द्वारा अथवा तत्र गोमयेन, शुष्कगोमयस्य प्रदाहेन यः औष्ण्यानुभवः, तादृशशय्या, तदुपरि शय्यां संस्थाप्य यदि कश्चन तत्र स्वेदनम् अनुभवति, तादृशशय्यायाः, तादृशव्यवस्थायाः होलक इति पदम्। एतत् पदं चरकेण कृतं, जेन्ताक इति चरकेण कृतं, प्रक्रिया अपि तेनैव अन्विष्टा। तस्मात् कारणात् नूतन आविष्काराय वा ग्रन्थान्तः व्यवहाराय वा एवं तत्र पदानि स्रष्टुं शक्यन्ते, सा स्वसंज्ञा इति भवति। कदाचित् भवन्तः इदं पाणिनीये स्वसंज्ञा किमर्थं सृष्टा इति चेत् तत्र तावत् लाघवार्थमिति पूर्वमेव दृष्टवन्तः। यतोहि सूत्रे सर्वत्रापि लाघव अल्पाक्षरत्वं यदि साधनीयं, स्वसंज्ञया तत् साध्यते। अयं प्रश्नः भवति, सामान्यतः अस्य उत्तरं न चिन्त्यते। पाणिनिमहर्षिः अल्पाक्षरम् असन्दिग्धम् इत्यत्र सूत्रेषु अल्पाक्षरत्वं साधितवान्। कथं साधितवान्? प्रायः तन्त्रयुक्त्या साधितवान्। स्वसंज्ञा इति व्यवस्था भवितुमर्हति इति यदि शोधकर्ता जानाति, तर्हि स्वसंज्ञाम् उपयुज्य कथमहं ग्रन्थस्य लाघवं साधयामि, ग्रन्थे विवरणं न्यूनीकरोमि इति। अतः प्रायः पाणिनिः महर्षिः अपि तन्त्रयुक्तिविदेव, तन्त्रयुक्तिप्रेरितः एव यतः आसीत्, अतः तेन एवं व्यवस्था कल्पिता स्यात् इति। यतोहि शोधकर्तारः वदन्ति यत् पाणिनीय अष्टाध्याय्यामपि 18 वा 19 वा तन्त्रयुक्तयः द्रष्टुं शक्यन्ते, परन्तु स्वसंज्ञातन्त्रयुक्त्या नामकरणेन सः ग्रन्थलाघवं सम्पादितवान् स्यात् इत्यपि एकः नूतनः अंशः अस्माभिः चिन्तयितुं शक्यः। अतः तन्त्रयुक्तीनां वैशिष्ट्यं, महत्त्वम् अस्माभिः ज्ञायते। तन्त्रयुक्ति संस्कृतान्तःकरणः कश्चन शोधकर्ता शास्त्रविद् भवति चेत् तस्य औट्पुट्, तस्य ज्ञानं, तस्य ग्रन्थाः कीदृशाः भवन्ति? पाणिनि अष्टाध्यायी सदृशाः भवितुम् अर्हन्ति इति। यतोहि अधुना जनाः
पाणिनि अष्टाध्याय्यां कम्प्यूटेशनल् लिङ्ग्विस्टिक्स् कथमस्ति इत्यादि कुर्वन्तः सन्ति। रिसर्च् अद्यावधि शोधकार्यं प्रवर्तते। तर्हि तत्र सर्वत्रापि तत्र तन्त्रयुक्तिप्रशिक्षणं प्रायः तन्मनसि स्यात्। यतोहि तस्यापि किञ्चन प्रमाणमस्ति। उपनिषत्सु प्रायः भवन्तः स्मरेयुः आदिमे व्याख्याने उपनिषदः एव प्रेरिकाः एतादृशव्यवस्थितचिन्तनस्य इत्युक्तम्। उपनिषदि तत्र नानावादविवादाः भवन्ति स्म। तदुत्तरकाले तत्र तन्त्रयुक्तीनां निर्वहणम् अथवा निर्माणं जातं स्यात्। तदनन्तरं प्रायः भगवान् पाणिनिः आविर्बभूव। तादृशे बौद्धिके वातावरणे उपनिषत् सदांसि यानि आसन् तत्र एवं व्यवहारान् श्रुत्वा तदनन्तरं ततः निष्पन्नतन्त्रयुक्तिव्यवहारं च ज्ञात्वा तदनन्तरं प्रायः सः अष्टाध्याय्यादिकं रचितवान् स्यात्। तस्यापि प्रेरणं तन्त्रयुक्त्याः स्यात् इति वयं चिन्तयितुं शक्नुमः, ऊहितुं शक्नुमः। तस्मात् इदं तस्य तन्त्रयुक्तेः महत्त्वं, तन्त्रयुक्तिसंस्कारस्य महत्त्वं द्योतयति। किन्तु दुर्भाग्यवशात् यथा मया पूर्वमुक्तं सर्वेषां तत्तच्छास्त्रसंस्कारः अस्ति, किन्तु तन्त्रयुक्तिसंस्कारः न्यूनः जातः इति कारणेन कश्चन शास्त्रविदपि यदि सः ग्रन्थं रचयितुम् उद्युक्तः मम ग्रन्थे के अंशाः भवेयुः इति शास्त्रविदपि इतः विषयान् ग्रहीतुं शक्नोति। यथा आधुनिक रिसर्च् मेथडालजी रूपेण तन्त्रयुक्तिः भवति वा न वा, अवश्यमेव भवति। यतोहि तत्र तादृशाः अंशाः सन्ति। शास्त्रसंस्कारवान् अपि यदि तत्र तन्त्रयुक्तिसंस्कारवान् न स्यात् तर्हि तस्य शास्त्रग्रन्थे अपि तत्र केचन गुणाः न्यूनाः एव स्युः इति। अतः तेषामपि तन्त्रयुक्तिसंस्कारः अपेक्षितः इति तस्य महत्त्वं ज्ञायते। अतः एवं स्वसंज्ञायाः महत्त्वं वयं पश्यन्तः स्मः। इतः अपेक्षितस्थले तत्रापि पुनः तत्र उपकरणानि सर्वत्र उपलभ्यन्ते। तन्त्रयुक्तिः नानाविधानि उपकरणानि प्रयच्छति, परन्तु मम ग्रन्थे तेषाम् आवश्यकता अस्ति वा इति परिशीलये। आवश्यकता यदि न स्यात् अनपेक्षितानाम् उपकरणानाम् उपयोगः न कर्तव्यः। यदि अवश्यम् अपेक्षितं तर्हि अवश्यमेव उपयोक्तुं शक्यते। अतः तादृश पवर्फुल् टूल् किट् तन्त्रयुक्ति सच पवर्फुल् टूल् किट् सः तस्य प्रयोगं, तस्य प्रयोगस्य परिशीलनं च तत्र परीक्षकः कुर्यात्, येन ग्रन्थस्य स्तरः, गुणवत्ता इत्यादिकं सम्यक् ज्ञातुं शक्यते। एवञ्च अन्तिमे अस्मिन् प्रविभागे वयं दृष्टवन्तः यत् भाषापरिष्काराय याः युक्तयः सन्ति ताः भाषास्पष्टीकरणे सहकुर्वन्ति, विवरणे विषयवस्तुनः विवरणे सहकुर्वन्ति, अर्थं सङ्केतयितुमपि तेषां कार्यमस्ति, आविष्कारार्थं स्वग्रन्थे लाघवेन व्यवहारार्थं स्वसंज्ञा सृष्ट्यर्थमपि तत्र सहकुर्वन्ति इत्येवं 32 तन्त्रयुक्तयः सोदाहरणं ते तत्र वयं तत्र अवगाहनं कृतवन्तः। तेन संस्कृतान्तःकरणाः स्वस्य शोधकार्यम् अत्यन्तं परिष्कृतं, शुद्धं, बोधजनकं च कर्तुं शक्नुयाम। आदौ विषयवस्तुसृष्ट्यर्थं युक्तयः, तदनन्तरं स्ट्रक्चरिङ्ग् तद्दृष्ट्या युक्तयः, अनन्तरं भाषापरिष्कारदृष्ट्या युक्तयः इति वयं दृष्टवन्तः। एतेन अत्यन्तं स्वशोधाभिव्यक्तौ परिष्कारं प्राप्नुयाम इति शम्। एवं 32 तन्त्रयुक्तयः अस्माभिः दृष्टाः, यत्र शोधविषयनिर्माणाय 11 युक्तयः, प्रबन्धसंरचनाय 12 युक्तयः, भाषावैदग्ध्यविकासाय 9 युक्तयः इति उदाहरणानि च विवेचितानि। परन्तु सर्वेपि अंशाः शोधसंरचनार्थं उक्ताः वा इति चेत् प्राधान्येन सर्वेपि अंशाः उक्ताः कण्टेण्ट् स्ट्रक्चर् लैंग्वेज इति दृष्ट्या। परन्तु कानिचन आधुनिकानि कानिचन पुस्तकानि सन्ति, MLA बुक् फार् रिसर्च् पेपर् रैटर्स् इत्यादि। तत्र शोधलेखनकर्तॄणां कृते स्टैलिस्टिक् डीटेल्स्
तत्र कथं कथं रेफरेन्स् दातव्यं, पङ्क्चुयेशन् कुत्र भवेत् इत्यादि, तत्र चिह्नानि कुत्र कुत्र योजनीयानि, अनन्तरं यदि पुस्तकं चेत् तद्विषये तत्र आकरग्रन्थसूची तत्र कथं भवेत्, यदि शोधलेखः चेत् तत्र तस्य आकरग्रन्थसूच्यां तस्य निवेशः कथं भवेत्, अनन्तरं ग्रन्थस्य कस्यचन अध्यायस्य उल्लेखः चेत् आकरग्रन्थसूच्यां कथं भवेत् इति पङ्क्चुयेशन्, रेफरेन्स् इत्यादि विषयेषु केचन विषयाः ज्ञातव्याः सन्ति, ते तन्त्रयुक्तिषु नोक्ताः। तर्हि तत्र अत्र कथं कर्तुं शक्यते इति चेत्, यथा स्वामी विवेकानन्दः अवोचत्, बेस्ट् आफ् द वेस्ट् एंड बेस्ट् आफ् द ईस्ट इति। बेस्ट् आफ् द ईस्ट भारतस्य अत्यन्तं प्रकृष्टा शोधपद्धतिः तन्त्रयुक्तिः इत्यत्र संशीतिर्नास्ति, परन्तु तत्रापि निवेशनीयाः अंशाः सन्ति। पूर्वोक्त स्टैलिस्टिक् आस्पेक्ट्स्, रेफरेन्सिंग मेथडालजी, पंक्चुएशन्स इत्यादि तत्सर्वं तत्र पाश्चात्यपद्धत्या ये विषयाः प्राप्यन्ते तत्र संयोज्य तत्र अग्रे अस्माभिः गन्तुं शक्यते। तस्मात् कारणात् उभयोः सङ्गमः यदि क्रियते तर्हि अस्माकमपि लाभाय, पाश्चात्यपद्धतिमनुसरतामपि लाभाय भवति इति अयम् अंशः मनसि निधातव्यः। एताभिस्तन्त्रयुक्तिभिः रिसर्च पेपर राइटर्स नाम शोधपत्रलेखकाः, शोधमार्गदर्शकानामपि, मार्गदर्शक सूपर्वैसर्स् इति भवन्ति, तेषां किं कार्यं, ते कथं मार्गदर्शनं कुर्युः, एवं मम शोधच्छात्रः एतान् अंशान् अन्तर्भाव्य स्वस्य कार्यं करोति वा इति ते मार्गदर्शकाः अपि इतः मार्गदर्शनं प्राप्तुं शक्नुयुः। न केवलं तावत् इन् द रिसर्च कांटेक्स्ट, माध्यमेषु अपि लेखनानि दृश्यन्ते, प्रसिद्धलेखनानि दृश्यन्ते, तान्यपि लेखनानि एतत् तन्त्रयुक्ति प्रेरिततया लेखितुं शक्यन्ते। न केवलं तावत् यथा मया उक्तं, शोधलेखकः, शोधपरीक्षकः, शोधमार्गदर्शकः, अन्ये पुस्तकलेखकाः सर्वेपि अनेन प्रेरणां मार्गदर्शनं च प्राप्तुम् अर्हन्ति। तस्मात् अतः नानाविधजनाः, नानाशास्त्रस्य जनाः, विज्ञानादारभ्य राजनीतिपर्यन्तं सर्वेषु क्षेत्रेषु प्रयोगम् अर्हन्ति एताः तन्त्रयुक्तयः। उदाहरणानि तु प्रदर्शितानि। प्राचीनविज्ञानस्य, प्राचीनराजनीतेः तस्य आधुनिकदृष्ट्यापि प्रयोगः अवशिष्टः, तावदेव कर्तव्यमित्येव एतावत्पर्यन्तं न ज्ञातमासीत्, इदानीं तत्र प्रस्तुतमस्ति। तस्मात् कारणात् आधुनिकराजनीतौ, आधुनिकविद्यासु अस्य प्रयोगः कर्तव्यः, कृत्वा तस्य लाभं जनाः, तर्हि सर्वक्षेत्रे अस्य अन्वयः, सार्वत्रिकत्वम् अस्य अस्ति इति पूर्वमपि, पूर्वकाले अपि आसीत्। अधुनातनकाले अस्य पुनराविष्कारः जातः अथवा अवगमनं जातम्, एवं भारतीया काचित् पद्धतिः अस्ति इति, तस्य प्रयोगः मात्रम् अवशिष्यते इति। अतः इयं तन्त्रयुक्तिः भारतीयज्ञानपरम्परायाः साक्षात् उपयोगार्हम् एकं योगदानं। नाम एतदुपरि किञ्चित् रिसर्च् करणीयमिति नास्ति। नाम इंडियन नॉलेज सिस्टम्स इति एषु दिनेषु प्रसिद्धमस्ति खलु, तदुपरि शोधं कृत्वा, शोधकार्यं कृत्वा तदनन्तरं तस्य उपयोगः करणीयः। जलमस्ति वा न वा इति विज्ञानं प्राप्तव्यं। वैद्यकीयविषयेषु सर्वत्रापि पुनः तत्र शोधकार्यं कृत्वा इत्यादि तस्य प्रतिष्ठापनीयमस्ति। रेडिमेड औट्पुट् फ्रम् इंडियन नॉलेज सिस्टम, नाम साक्षात् श्व एव अद्यैव उपयोक्तुं शक्यते इति सिद्ध किञ्चित् ज्ञानं यत् भारतीयज्ञानपरम्परातः अधुनापि अस्ति, तत् तन्त्रयुक्तिज्ञानं, तस्य उपयोगेन सर्वे तत्र शोधलेखकाः, शोधकार्यपराः लाभान्विताः अवश्यमेव भवन्ति।